श्री ललिता पंचरत्नम्। प्रातस्मरामि ललिता वदनारविन्दम् बिम्बाधरं प्रतुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्टलाढ्यं मन्दस्मितं मृगमथोज्ज्वलबालदेशम्। प्रादर्भजामि ललिता भुजकल्पवल्लीं रत्नाङ्गुलीयलसत्तङ्गुलिवल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां कुण्ड्रेक्षु चाबकुसुमेषु सृणीर्भतानां। प्रादर्णमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुभूतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुसत्वजसुदर्शनलाञ्छनाढ्यम्। प्रातस्तु वे परशिवां ललितां भवानीं त्रयन्दवेद्यविभवां करुणानवध्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निकमवाङ्मनसादिधूरां। प्रादर्वतामि ललिते दवपुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवदेवि वचसा त्रिपुरेश्वरीति। यश्लोकपञ्चकमितं ललिताम्बिकायाः सौभाग्यतं सुललितं पडति प्रभाते तस्मै तथाधिललिता जडति प्रसन्ना विद्यां श्रियं विपुलसौख्यमनन्दकीर्तिम्। श्री ललिता पंचरत्नम्। प्रातस्मरामि ललिता वदनारविन्दम् बिम्बाधरं प्रतुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्टलाढ्यं मन्दस्मितं मृगमथोज्ज्वलबालदेशम्। प्रादर्भजामि ललिता भुजकल्पवल्लीं रत्नाङ्गुलीयलसत्तङ्गुलिवल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां कुण्ड्रेक्षु चाबकुसुमेषु सृणीर्भतानां। प्रादर्णमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुभूतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुसत्वजसुदर्शनलाञ्छनाढ्यम्। प्रातस्तु वे परशिवां ललितां भवानीं त्रयन्दवेद्यविभवां करुणानवध्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निकमवाङ्मनसादिधूरां। प्रादर्वतामि ललिते दवपुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवदेवि वचसा त्रिपुरेश्वरीति। यश्लोकपञ्चकमितं ललिताम्बिकायाः सौभाग्यतं सुललितं पडति प्रभाते तस्मै तथाधिललिता जडति प्रसन्ना विद्यां श्रियं विपुलसौख्यमनन्दकीर्तिम्।
श्री ललिता पंचरत्नम्। प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं प्रतुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्टलाढ्यं मन्दस्मितं मृगमथोज्ज्वलबालदेशम्। प्रादर्भजामि ललिता भुजकल्पवल्लीं रत्नाङ्गुलीयलसत्तङ्गुलिवल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षु चाबकुसुमेषु सृणीर्भतानां। प्रादर्नमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुभूतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुसत्वजसुदर्शनलाञ्छनाढ्यम्। प्रातस्तु वे परशिवां ललितां भवानीं त्रयन्दवेद्यविभवां करुणानवध्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निकमवाङ्मनसादिधूरां। प्रादर्वतामि ललिते दवपुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवदेवि वचसा त्रिपुरेश्वरीति। यश्लोकपञ्चकमितं ललिताम्बिकायाः सौभाग्यतं सुललितं पडति प्रभाते तस्मै तथाधिललिता जडति प्रसन्ना विद्यां श्री